Yeah.
सप्तहोतकं सन्तमो सप्तहोतेत्याजक्षते परोक्षेण परोक्षप्रिया इमहि देवाः षड्होतो हवैनामैषः तं वा एतकं षड्होतकं सन्तमो षड्होतेत्याजक्षते परोक्षेण परोक्षप्रिया इमहि देवाः पञ्चहोतो हवैनामैषः तं वा एतं पञ्चहोतकं सन्तमो पंचहोतेक्षते परोक्षेण परोक्षप्रियाजमहि देवाः चतुर्होत हवैनामैषः संवायेतच्चतुर्होतकं सन्तमः चतुर्होतेत्याजक्षते परोक्षेण परोक्षप्रियाजमहि देवाः ॐ नमः सूर्यो भारतजन्तरो वयं देवामदित्यो
कण्णो देव अनुमदन्तु यज्ञो पश्चात् पुरस्ताद भयग्नोऽस्तु प्रमुञ्चमाना भुवनस्य रेदो गातुं दक्षेजमानाय देवाः राजाधिराजाय प्रदज्ञदायिने नमो वयं वैकेश्रवणाय कुर्महे त्वमेकमात्रभगवद्वत्यम् कामेश्वरो वैजेश्रवणो दधातु कुबेराय वैश्रवणाय महाराजाय नमः सद्गुरुपादुकाभ्यां नमः समस्तोपचारान् समर्पयामि अग्निवीलपुरोहितं यज्ञस्य देवमृत्युजं होदारं प्रधातम हरिः वां भगवान् देवकी सुधा
मृतां सर्वभवेनं शक्तिर्देवकिनन्दनाः सामाह्यं तस्य शान्त्यं चैतन्यञ्जनः कृष्णं कृष्णं महाविष्णुं ब्रह्मविष्णुं महेश्वरम् अनेकलोकदैत्यान्तं महाविपुरुषोत्तमम् ृष्टाद्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषेः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणादेवतां सर्वभवानुवेदां देवकेनन्दनस्तस्यभणादेवमन्त्रः शङ्खभृन्नन्दकीलकृतिकेलकान्तधन्वाविधाधरैत्यस्त्रम् ेत्यक्षरसहस्रनामपारायणेभिः
Oh,